वेलकम टू ईपीजी पाठशाला। भवद्भ्यः समेभ्यः ईपीजी पाठशाला परियोजनायां सुस्वागतं व्याहरामि। अहं वैद्यसुब्रह्मण्याभिधेयः। अहं राष्ट्रियसंस्कृतसंस्थानस्य वेदव्यासाख्ये परिसरे व्याकरणविभागे अतिथिप्राध्यापकरूपेण कार्यरतः अस्मि। भवद्भ्यः सर्वेभ्यः भट्टोजिदीक्षितविरचिते शब्दरत्नव्याख्यानविभूषिते प्रौढमनोरमा इत्याख्ये ग्रन्थे माहेश्वरसूत्रेषु हकारद्वयोच्चारणप्रयोजनम् इत्यमुं विषयम् अधिकृत्य बोधयामि। पाठस्य नाम माहेश्वरसूत्रेषु हकारद्वयोच्चारणप्रयोजनम्। अस्मिन् पाठे मुख्याः अंशाः हकारद्वयोच्चारणस्य किं प्रयोजनम् इति, तत्र शब्दरत्नव्याख्याने कं विषयमधिकृत्य हकारद्वयोच्चारणप्रयोजनमधिकृत्य किं प्रतिपादितम् इति च अत्र पाठे प्रस्तूयते मया। 14 माहेश्वराणि सूत्राणि वर्तन्ते इति सर्वैः विदितमेव। पाणिनिना महेश्वरप्रसादात् इमानि सूत्राणि लब्धानि। तानि च ऐवुन्, ऋलुक्, एवोङ्, ऐयौच्, हयवरट्, ळण्, ञमङणनम्, झभञ्, घडधश्, जबगडदश्, ख, फ, छ, ठ, थ, चटतौ, कपै, शससर्, हल् इति। ऐवुन्, ऋलुक्, एवोङ्, ऐयौच् इत्येतैः सूत्रैः अच् प्रत्याहारघटिताः बोध्यन्ते। तदुत्तरं हयवरट्, ळन्, ञमङणनम्, झभञ्, घडधश्, जबगडदश्, ख, फ, छ, ठ, थ, चटतौ, कपै, शससर्, हल् इत्येतैः सूत्रैः हल् प्रत्याहारो बोध्यते। हल् प्रत्याहारे सर्वेपि वर्णाः हल् वर्णाः सकृदुपदिष्टाः हकारं विहाय। हकारस्तु द्विः उपदिष्टः दृश्यते, हयवरट् इत्यस्मिन् सूत्रे, हल् इति सूत्रे च। तर्हि अस्माकं मनसि प्रश्नः समुदेति, किमर्थम् अयं हकारः द्विः उपदिष्टः? यथा अन्ये वर्णाः सकृदुपदिष्टाः तद्वत् अस्यापि सकृदेव उपदेशः अलम् इति। एवं हकारस्य वारद्वय उच्चारणस्य किञ्चित् प्रयोजनं दृश्यते अस्मिन् व्याकरणशास्त्रे। तानि प्रयोजनानि कानि इत्यधिकृत्य अस्मिन् पाठे अग्रे निरूप्यते। आदौ अमुं विषयम् अधिकृत्य पश्यामः। सर्वेपि वर्णाः सकृदुपदिष्टाः, अयं हकारः द्विः उपदिष्टश्चेत् एतैः माहेश्वरसूत्रैः वर्णानाम् उपदेशः क्रियते। अतः सर्वेषां वर्णानाम् उच्चारणं न्यायतः प्राप्तम्। हकारस्तु द्विः उपदिष्टः, अतः कथमः हकारः न्यायतः प्राप्तोच्चारणः इति संशयः जायते। तथा सति श, श, स इत्येतैः सह ऊष्मभिः वर्णैः सह उपदेशात् श, श, सर्, हल् इत्यत्र वर्तमानः हकारः न्यायतः प्राप्तोच्चारणः। तर्हि हयवरट् सूत्रे वर्तमानः हकारः अतिरिक्तः इत्यायाति। तर्हि किमर्थं हयवरट् सूत्रे हकारोपदेशः इति प्रश्नः मनसि उदेति। हयवरट् सूत्रे हकारोपदेशस्य 4 प्रयोजनानि वर्तन्ते। हयवरट् इति सूत्रे हकाराभावे यवरट् इत्येव सूत्रं स्यात्।
तथा सति येषु विधिसूत्रेषु अट् अश् हश् इन् एते प्रत्याहाराः उपात्ताः तेषु प्रत्याहारेषु हकारस्य ग्रहणं न स्यात्। तर्हि तत्तद् विधिसूत्रैः यानि कार्याणि विहितानि तानि कार्याणि हकारे परे वा उत हकारम् उद्दिश्य विहितं कार्यं वा न स्यात् इत्यभिप्रायः। अथ प्रथमं प्रयोजनं हयवर्ट् इति सूत्रे हकाराभावे अट् प्रत्याहारे हकारस्य ग्रहणं न स्यात्। तथा सति अट्कुप्वाङ्नुं व्यवायेपि इत्यस्मिन् सूत्रे विद्यमानेन अट् प्रत्याहारेण हकारस्य ग्रहणं न स्यात्। तथा सति को दोषः इति चेत् उच्यते अत्र। तदर्थम् अस्य सूत्रस्य आदौ अर्थः ज्ञातव्यः। अट्कुप्वाङ्नुं व्यवायेपि इति इदं सूत्रं नत्वविधायकं सूत्रं, नकारस्य नकारादेशं विदधाति इदं सूत्रं। रसाभ्यां नोणः समानपदे इति संपूर्णं सूत्रम् अत्र अनुवर्तते। रेफशकाराभ्यां परत्र यदि नकारः अट् कवर्ग पवर्ग आम् नुम्भिः इत्येतैः व्यस्तैः यथासंभवं मिलितैश्च व्यवधाने सत्यपि नकारस्य नत्वं भवति इत्यस्य सूत्रस्य अर्थः भवति। उदाहरणम् अस्य सूत्रस्य तु रामेण इति। रामशब्दात् टा प्रत्यये कृते, राम इत्यस्मात् प्रातिपदिकात् टा प्रत्यये कृते, तस्य टा प्रत्ययस्य टाङ्गसिंहसामिनात् स्याः इति सूत्रे इनादेशे राम इन इति जाते आद्गुणः इति सूत्रेण गुणे कृते रामेण इति जाते तत्र रेफ नकारयोर्मध्ये आकार मकार एकार इहि वर्णैः व्यवधानात् नस्य नत्वं न स्याद् रसाभ्यां नोणः समानपदे इति सूत्रेण। तत्र नस्य नत्वसिद्ध्यर्थम् आरब्धम् इदं सूत्रम्। तत्र आकारः अट् प्रत्याहारे अंतर्भवति, मकारः पवर्गे अंतर्भवति, एकारः पुनः अट् प्रत्याहारे अंतर्भवति। अतः एतैः अट् कवर्ग पवर्ग आङ् नुम्भिः अत्र व्यवधाने सत्यपि नस्य नत्वं भवति इति कथनात् अत्रापि रेपात् व्यवहितस्य नस्य नत्वे रामेण इति रूपं सिद्ध्यति। प्रकृते अट् प्रत्याहारे हकारस्य अभावे अर्हेन इत्यत्र नस्य नत्वं न स्यात्। अर्ह इत्यस्मात् प्रातिपदिकात् तृतीयैकवचने टा प्रत्यये, टा प्रत्ययस्य पूर्वोक्तवत् टाङ्गसिंहसामिनात् स्याः इत्यनेन सूत्रेण इनादेशे गुणे अर्हेन इति रूपम्। अर्हेन इति जाते। ततः परम् अत्र नकारस्य णत्वम् अट्कुप्वाङ्नुं व्यवायेपि इति सूत्रेण वक्तव्यम्। परन्तु तन्न स्यात्, यतः रेफात् परत्र नकारः हकारेण व्यवहितोऽस्ति, एकारेण च व्यवहितोऽस्ति। एकारस्तु अट् प्रत्याहारे अंतर्भूतः, हकारस्तु अट् प्रत्याहारे नान्तर्भूतः हयवर्ट् इति सूत्राभावात् यावरट् इत्येव सूत्रस्य सत्वात् अधुना। अतः अट् प्रत्याहार अनन्तर्भूतेन एकेन हकारेण अत्र व्यवधानात् नस्य नत्वं न स्यात्। इष्यते तु अत्र नत्वम्। अतः अर्हेण इति रूपसिद्धिः न स्यात् इति धिया अयं हकारः पूर्वत्रापि उपदिष्टः हयवर्ट् इत्यत्र च। अतः हयवर्ट् इति सूत्रं प्रणीतम्। तेन अट् प्रत्याहारे हकारः प्रविष्टः वर्तते। अतः हकारः अट् प्रत्याहारे अंतर्भूतः इति कारणात् अर्हेन इत्यत्र द्वाभ्याम् अड्वर्णाभ्यां हकार एकाराभ्यां व्यवधानात् अत्र नस्य णत्वं सुतरां सिद्ध्यति अट्कुप्वाङ्नुं व्यवायेपि इत्यनेन सूत्रेण। अतः हयवर्ट् इति सूत्रे इदम् एकं प्रयोजनं
साधयितुं तत्र हकारस्य उच्चारणम् आवश्यकम्। एवं द्वितीयं प्रयोजनम्, अश् प्रत्याहारे च हकारस्य ग्रहणं न स्यात् यदि हयवर्ट् इति सूत्रे हकारो न स्यात्। तर्हि देवा हसन्ति इति यद्रूपम् इष्टं तन्न सिद्ध्येत्। आदौ अस्य रूपस्य सिद्धिं पश्यामः। ततः प्राक् अत्र व्याकरणशास्त्रे अन्वाख्यानं त्रिधा क्रियते। त्रयः पक्षाः वर्तन्ते अन्वाख्यानाय। प्रथमः पक्षः क्रमिकान्वाख्यानं, द्वितीयः पक्षः पदान्वाख्यानं, तृतीयः पक्षः वाक्यान्वाख्यानम् इति। प्रकृते पदान्वाख्यानं नाम किं, वाक्यान्वाख्यानं नाम किम् इति ज्ञातव्यं। क्रमिकान्वाख्यानं नाम किम् इत्यमु अस्य पक्षस्य प्रकृते सम्बन्धाभावात् तं पक्षं परित्यज्य अन्यौ यौ पक्षौ वर्तेते तान् अधिकृत्य ब्रवीमि। यत्र लक्षणानां सूत्राणां प्रवृत्तिः केवलम् एकस्मिन् पदे भवति तद्भवति पदान्वाख्यानम्। अर्थात् एकं पदं लक्षणप्रवृत्तिस्थलं भवति, तदुच्यते पदान्वाख्यान शब्देन। तादृशम् अन्वाख्यानं पदान्वाख्यानम् इति कथ्यते। अपरमस्ति वाक्यान्वाख्यानं। तत्र एकं वाक्यमेव लक्ष्यं भवति, तस्मिन् वाक्यरूपे लक्ष्ये लक्षणानां सूत्राणां प्रवृत्तिर्भवति। उदाहरणार्थं रामः गच्छति इति वाक्यं। तत्र लक्षणानां प्रवृत्तिः रामसु गम्ति इत्यस्मिन् वाक्ये लक्षणानां प्रवृत्तिर्भवति। तस्मिन् लक्ष्ये बहूनां सूत्राणां युगपत् प्रवृत्तिर्भवितुम् अर्हति। तत्र सकारस्य ऋत्वविधानार्थं ससुचोरुः इति प्रवर्तेत, शब् विधानार्थं कर्तरिशब् इत्यपि प्रवर्तेत। राम सु गम्ति इतीदं वाक्यं लक्षणानां प्रवृत्ति विषयकं भवति। अस्मिन् एकस्मिन् अपरिष्कृते वाक्ये, अपरिनिष्ठिते वाक्ये लक्षणानां प्रवृत्तिर्भवति, सूत्राणां प्रवृत्तिर्भवति। तथा सति रामसुगम्ति इत्यवस्थायां नानासूत्राणि युगपत् प्रवर्तन्ते। सुप्रत्ययस्य ऋत्वविधानार्थं सजजुषोरुः इति सूत्रं प्रवर्तते। तथा धातोः परत्र शब् विधानार्थं कर्तरिशब् इति सूत्रं च प्रवर्तते। एवं रीत्या नानासूत्राणि युगपत् प्रवर्तन्ते अस्मिन् वाक्याख्ये लक्ष्ये। तथा सति किं कार्यम् आदौ कर्तव्यम् इति चेत् पूर्वोपस्थितिकम् अन्तरङ्गम् इति मत्वा पूर्वोपस्थितस्य कार्यस्य विधानार्थं यानि सूत्राणि तानि सूत्राणि आदौ प्रवर्तन्ते। ततः परम् उत्तरोत्तराणि कार्याणि कर्तव्यानि। एवं च अस्मिन् वाक्यान्वाख्यानपक्षे देवा हसन्ति इति रूपं न स्यात्। तत्र वाक्यं किं, देव जस् हस् झि इति इदं वाक्यम्। अत्र पूर्वोपस्थितिकत्वेन आदौ देवा जस् इति पदसम्बन्धिकार्यं प्रवर्तते अन्तरङ्गत्वेन। तर्हि देव जस् हस् झि इत्यवस्थायां जकारस्य चुटु इति सूत्रेण इति संज्ञायां लोपे देव अस् हस् झि इति जाते। तदुत्तरम् अकः प्रथमाद्वितीयोर् अचिपरे पूर्वसवर्णदीर्घ एकादेशः स्यात् इत्यर्थकेन प्रथमयोः पूर्वसवर्णः इति सूत्रेण पूर्वसवर्णदीर्घे कृते देवास् हस् झि इति जाते। सकारस्य ऋत्वे देवार् हस् झि इति जाते। इदानीम् अत्र भो भगो घो अपूर्वस्य योषि इत्यनेन सूत्रेण यत्वेन भाव्यम्। तत्र सूत्रे अश् प्रत्याहारः उपात्तः वर्तते। अशिपरे अवर्णपूर्वकस्य रोः यादेशः स्यात् इति तस्य सूत्रस्य अर्थः। तथा सति हकारः इदानीं हयवर्ट् इत्यत्र नोपदिष्टश्चेत् तर्हि अश् प्रत्याहारे हकारस्य ग्रहणं न स्यात्। तथा सति देवार् हस् झि इत्यवस्थायां हकारः हश् प्रत्याहार अनन्तर्भूतः वर्णः परत्र वर्तते इति
ऋत्वस्य यत्वं न स्यात्। अतः हकारः तत्र उपदेष्टव्यः। येन अत्र यत्वं स्यात्। हकारे उपदिष्टे सति अश् परत्र वर्तते इति कारणात् ऋत्वस्य यत्वं भवति। तदुत्तरं लोपशाकल्यस्य इति सूत्रेण यकारस्य लोपे देवा हस् झि ततः परं हस् झि इति सम्बन्धि कार्याणि प्रवर्तन्ते। देवा हसन्ति इति रूपं सिद्ध्यति। एवं च देवा हसन्ति इति रूपसाधनाय हयवर्ट् इति सूत्रे अकारस्य ग्रहणम् आवश्यकं। येन अश्प्रत्याहारे हकारस्य ग्रहणं स्यात्। तद्वारा देवा हसन्ति इत्यत्र भोभगो अपूर्वस्य योषि इति सूत्रेण यत्वं तदुत्तरं लोपशाकल्यस्य इत्यनेन लोपश्च सिद्ध्यति। अतः देवा हसन्ति इति रूपसिद्ध्यर्थं हयवर्ट् इति सूत्रे हकारोपदेशः कर्तव्य एव। अतः तृतीयं प्रयोजनं हयवर्ट् इति सूत्रे हकारः यदि न स्यात् तर्हि पाणिनिना एकं सूत्रं प्रणीतं वर्तते हषि च इति। इदं सूत्रमेव न स्यात्। हश् इति प्रत्याहारो न स्यात् तर्हि यश् इति प्रत्याहारः स्यात्। तर्हि तद्वत् सूत्रमपि हषि च इति न स्यात्, यशि च इति स्यात्। हषि च इति सूत्रं किं विदधाति? अप्लुताद् अतः परस्य रोः उत्वं विदधाति हषि परे इदं सूत्रम्। एवं सति हयवर्ट् इति सूत्रे हकाराभावे देवो हसति इति रूपं न स्यात्। अत्रापि वाक्यान्वाख्यानपक्षे पूर्वोक्तवत् देवसुहस्ति इति इदम् एकं वाक्यं लक्षणानां प्रवृत्तये स्थलं भवति। अस्मिन् लक्ष्ये देवसुहस्ति इत्यवस्थायां ससजुषोरुः इति सूत्रेण सकारस्य ऋत्वे कृते अनुबन्धलोपोत्तरं देवर् हस्ति इति जाते। इदानीं तत्र ऋत्वस्य उत्वं कर्तव्यं हषि च इति सूत्रेण। परन्तु हयवर्ट् इति सूत्रे हकाराभावे यशि च इति सूत्रस्य सत्वात् तत्र हकारस्य यश् प्रत्याहार अनन्तर्भूतत्वात् ऋत्वस्य उत्वं न स्यात्। अतः हषि च इति सूत्रसिद्ध्यर्थं हकारस्य हश् प्रत्याहारे अंतर्भवनार्थं देवसुहस्ति इति इदं वाक्यं लक्षणानां प्रवृत्तये स्थलं भवति। अत्र अनुबन्धलोपोत्तरं सजजुषोरुः इति सूत्रेण सकारस्य ऋत्वे कृते देवर् हस्ति इति जाते। अत्र यशि च इति सूत्रसत्वात् यश् प्रत्याहारे हकारस्य च अप्रवेशात् रेफस्य ऋत्वस्य उत्वं न स्यात्। अतः हषि च इति सूत्रसिद्ध्यर्थं तद्वारा हकारे परे हश्वर्णे परे ऋत्वस्य उत्वसिद्ध्यर्थं हषि च इति सूत्रेण हयवर्ट् इति सूत्रे हकारः उपदेष्टव्यः। ऋत्वस्य उत्वोत्तरं गुणे कृते देवो हसति इति रूपं च सिद्ध्यति। अतः देवर् हस्ति इत्यवस्थायां ऋत्वस्य उत्वसिद्ध्यर्थं हषि च इति सूत्रसिद्ध्यर्थं च हयवर्ट् इति सूत्रे हकारः उपदेष्टव्यः। तद्वारा हषि च इति सूत्रं तेन देवर् हस्ति इत्यवस्थायां ऋत्वस्य उत्वं गुणे कृते देवो हसति इति रूपं च सिद्ध्यति। अथ चतुर्थं प्रयोजनं हयवर्ट् इति सूत्रे हकाराभावे इण् प्रत्याहारे हकारस्य ग्रहणं न स्यात्। तथा सति विभाषेटः इत्यस्मिन् सूत्रे इनश्रीध्वं लुङ्लिटां धोङ्गात् इत्यस्मात् सूत्रात् अणुवृत्ते इन् प्रत्याहारे हकारस्य ग्रहणं न स्यात्। विभाषेटः इति सूत्रं किं कथयति इति चेत् इण्णन्तादङ्गात् परो यो इट् ततः परत्र विद्यमानस्य शीध्वमः लुङः लिटः च यो धकारः तस्य धकारस्य मूर्धन्यादेशं विदधाति इदं सूत्रम्। तर्हि लिह् धातुः उभयपदी तत्र आत्मने पदे लिटि मध्यमपुरुष बहुवचने ध्वं प्रत्यये कृते लिह् ध्वम् इति जाते। द्वित्वे अभ्यास संज्ञायां हलादिशेष इति सूत्रेण हकारस्य लोपे लिलिह् ध्वम् इति जाते। ध्वं प्रत्ययस्य ईडागमे लिलिह् इध्वम् इति जाते। अत्र इन् प्रत्याहारे हकारस्य ग्रहणाभावात् लिह् धातुः इण्णन्तमङ्गं न स्यात्। तर्हि अत्र
विकल्पेन ध्वमः धकारस्य लिटः धकारस्य मूर्धन्यादेशो न स्यात्। लिलिहिध्वं लिलिहिढ्वम् इति द्वे रूपे न स्याताम्। इन प्रत्याहारे हकार प्रवेशाय हयवर्ट इति सूत्रे हकारोपदेशः कर्तव्यः। कृते सति इन प्रत्याहारे हकारस्य प्रवेशात् लिह् धातुः इन्नन्तमङ्गं ततः परत्र इडागमः वर्तते ततः परत्र लिटः धकारः वर्तते इति विभाषेटः इति सूत्रेण विकल्पेन धकारस्य ढकारादेशो भवति मूर्धन्यादेशो भवति लिलिहिध्वम् इति रूपं सिद्ध्यति। तदभावपक्षे लिलिहिध्वम् इति च रूपं सिद्ध्यति। एवञ्च एतेषु चतुर्षु प्रत्याहारेषु हकारग्रहणाय हयवर्ट इति सूत्रे हकारः उपदेष्टव्य एव। इदानीम् अत्र हयवर्ट सूत्रे हकारोपदेशस्य किं प्रयोजनम् इति प्रश्ने चतुर्षु प्रत्याहारेषु हकारग्रहणं प्रयोजनम् इत्युक्तम्। किम् एतावन्त्येव प्रयोजनानि सन्ति हयवर्ट इति सूत्रे हकारोपदेशस्य? इतोपि भवितुमर्हन्ति, इतोपि प्रत्याहारा भवितुमर्हन्ति यत्र हकारस्य ग्रहणावश्यकता वर्तते। तर्हि ग्रन्थकारेण यत्किञ्चित् प्रयोजनमस्ति तत् त्यक्तं वर्तते। हकारोपदेश प्रयोजनकथने न्यूनता वर्तते इत्याशंका अत्र जायते। तर्हि कुत्र कस्मिन् प्रत्याहारे हकारग्रहणार्थं हयवर्ट इत्यत्र हकारः उपदेष्टव्यः? यस्तावत् प्रत्याहारः एतेभ्यश्चतुर्भ्यः अतिरिक्तः इति। तर्हि सूत्रं वर्तते पुमक्कय्यं परे इति सूत्रं। पुमक्कय्यं परे इत्यस्मिन् सूत्रे अं प्रत्याहारः उपात्तः वर्तते। अस्मिन् अं प्रत्याहारे च हकारग्रहणं न स्यात् यदि हयवर्ट इति सूत्रे हकारोपदेशः न स्यात्। तर्हि अं प्रत्याहारे हकारग्रहणाय हयवर्ट सूत्रे हकारोपदेशः आवश्यक एव। एवं प्रयोजनस्य एकस्य सत्वात् कथम् इदं प्रयोजनं त्यक्तम् इति प्रश्नः। अस्तु, तर्हि अस्मिन् सूत्रे अं प्रत्याहारे हकारग्रहणे सति किं लक्ष्यं सिद्ध्यति इति प्रश्नः च मनसि जायते। तर्हि बहुपुं शब्दात् ककार हकारयोर अनुकरणं क्रियते। बहुपुं क ह इति एतादृशे अनुकृते लक्ष्ये बहुपुं शब्दात् ककार हकारयोर अनुकरणे बहुपुं क ह इति स्थिते हकारस्य अं प्रत्याहारेण ग्रहणात् अंपरक खै परे बहुपुं शब्दस्य मकारस्य ऋत्वं सिद्ध्यति इति प्रयोजनम् अं प्रत्याहारे हकारग्रहणस्य वक्तुं शक्यते इति। पुमक्कय्यं परे इति सूत्रस्य अर्थस्तु अंपरे खै पुमः ऋत्वं स्यादिति। तर्हि बहुपुं क इत्यत्र हकारः अं ततः परत्र ककारः वर्तते एवं च अंपरः खै वर्तते। तस्मिन् खै परे पुमः बहुपुं शब्दस्य पुमः मकारस्य ऋत्वं सिद्ध्यति इति अमः अं प्रत्याहारे हकारग्रहणस्य प्रयोजनम् एकं वर्तते एव। एवं सति इदं प्रयोजनं कथं त्यक्तम् इति न्यूनतादोषः आशंकितः अत्र। हयवर्ट सूत्रे हकाराभावे अं प्रत्याहारे च हकारग्रहणं न स्यादिति न्यूनतादोषः आशंकितः। तन्न युक्तं। ग्रन्थे यावन्ति प्रयोजनानि उक्तानि तावन्त्येव युक्तानि वर्तन्ते। अं प्रत्याहारे हकारस्य ग्रहणे किमपि प्रयोजनं नास्ति इति तात्पर्यम्। अतः अं प्रत्याहारे हकारस्य ग्रहणावश्यकता नास्ति। अतः हयवर्ट सूत्रे हकारग्रहणं कर्तव्यम् इत्यपि न। तर्हि हयवर्ट सूत्रे हकारग्रहणं तेषु चतुर्षु प्रत्याहारेषु एव हकारग्रहणाय न तु अं प्रत्याहारे हकारग्रहणाय। किमर्थं तथा उच्यते? बहुपुं क इत्यत्र ककार हकारौ अनुकृतौ तद् न सम्यक्। बहुपुं क इति यद् लक्ष्यं प्रदर्शितं पुमक्कय्यं परे इति लक्षणसूत्र प्रवर्तये तद् असाधु। किमर्थमिति चेत् शास्त्रेण अबोधितः अजव्यवहित हल् समुदायः असाधुः भवति। अत्र
ककार हकारयोः अनुकरणं वर्तते। स च समुदायः हल् समुदायः अजव्यवहित हल् समुदायः। स च अजव्यवहित हल् समुदायः न किंचित् शास्त्रेण अबोधितः वर्तते। शास्त्रेण अबोधितत्वात् तादृश अजव्यवहित हल् समुदायस्य असाधुत्वमेव। कथं ज्ञायते शास्त्रेण अबोधितः अजव्यवहित हल् समुदाय असाधुः इति? तर्हि अपरोपि प्रश्नः मनसि उदेति, किं शास्त्रेण बोधितः अजव्यवहित हल् समुदायः साधुः इति? एवं चेत् आम्, शास्त्रबोधित अजव्यवहित हल् समुदायः साधुः। तर्हि तत् कुत्र वर्तते? तादृश शास्त्रबोधित अजव्यवहित हल् समुदायः कुत्र? किं नाम शास्त्र अबोधित अजव्यवहित हल् समुदायः इति? शास्त्रेण अबोधितः अजव्यवहित हल् समुदायः असाधुः इत्ययम् अंशः सुट्तिथोः इत्यत्र इकारोच्चारणेन ज्ञापितः वर्तते। सुट्तिथोः इत्येव वक्तव्ये तिथोः इति तकार थकारयोर्मध्ये इकारोच्चारण सामर्थ्यात् अयं विषयः अवबुध्यते यत् शास्त्रेण अबोधितः अजव्यवहित हल् समुदायः असाधुः इति। तथा च बहुपुंक्ः इत्यत्र ककार हकारयोः प्रयोगः यः वर्तते अजव्यवहित हल् समुदायः सः शास्त्रेण अबोधितः इति कारणात् असाधुः भवति। तर्हि बहुपुंक्ः इति यद् लक्ष्यं बहुपुमक्कय्यं परे इति सूत्र प्रवर्तनाय यद् लक्ष्यं प्रदर्शितं तद् न युक्तम्, असाधु भवति। तादृशं लक्ष्यमेव न प्रसिद्ध्यति। अतः तत्र ऋत्वसम्पादनाय अम्प्रत्याहारे हकारग्रहणावश्यकता वर्तते। अतः यवरट् इति सूत्रे हकारोपदेशः कर्तव्यः इति यत् प्रयोजनं कथितं तद् न समीचीनम्। अस्मिन् विषये शास्त्रेण अबोधितः अजव्यवहितः हल् समुदायः असाधुः इत्यस्मिन् विषये आकरोपि प्रमाणं वर्तते अस्माकम्। अत्रैव सन्दर्भे अट् प्रत्याहारे हकारग्रहणाभावे किं स्यात्, कः दोषः इति प्रश्नं कृत्वा अर्हेन इत्यत्र अट्कुप्वाङ् व्यवायेपि इति सूत्रेण नत्वं न स्यात्, नत्वसिद्ध्यर्थम् अट् प्रत्याहारे हकारग्रहणावश्यकता वर्तते इत्युक्तं वर्तते। तत्र सन्दर्भे अट् प्रत्याहारात् कुत्र उपदिष्टाः, केषु विधिसूत्रेषु उपदिष्टाः इति प्रश्ने तत्र अट्कुप्वाङ् नुम् व्यवायेपि इत्येकं सूत्रमुक्तं, षश्चोटि इत्यपरं सूत्रं च उक्तं। तत्र अट्कुप्वाङ् नुम् व्यवायेपि इत्यस्य उदाहरणं प्रदर्शितम् अर्हेन इत्यत्र अस्य नत्वं न स्यादिति। षश्चोटि इत्यत्र अट् प्रत्याहारे अकारग्रहणाभावे कस्मिन् लक्ष्ये दोषो भवति इत्ययं विषयः नोक्तः तत्र कैयटेन स्वप्रदीपव्याख्यायाम्। किमर्थं नोक्तः? तत्र कारणं वर्तते। ततः प्राग् षश्चोटि इति सूत्रस्य अर्थः ज्ञातव्यः। पदान्तात् झयः परस्य शस्य छो वा स्याद् अटिपरे इति सूत्रस्य अर्थः। तर्हि पदान्तात् झयः परत्र विद्यमानस्य शकारस्य छकारादेशो भवति अट् प्रत्याहारे। तर्हि हकारस्य अट् प्रत्याहारे ग्रहणं चेत् तर्हि शकार हकारयोः अव्यवहिततया उच्चारणम् अपेक्षितं। तर्हि तादृशम् उच्चारणं नैव सम्भवति। तत्रापि बहुपुंक्ः इत्यत्र यथा वा अनुकरणं कृतं ककार हकारयोः तद्वत् शकार हकारयोर् अनुकरणं कृत्वा हकारः अट् प्रत्याहार घटकः वर्णः परत्र वर्तते इति शकारस्य चकारसिद्ध्यर्थम् एकं लक्ष्यं प्रसिद्ध्यति इति वक्तुं शक्यमासीत्, परन्तु कैयटेन तादृशप्रयासः न कृतः। अतः अस्मादपि आकरात् इदं प्रमाणं भवितुमर्हति शास्त्रेण अबोधितः अजव्यवहित हल् समुदायः असाधुः इति। एवञ्च शास्त्राबोधित अजव्यवहित हल् समुदायः असाधुः इति कारणात् बहुपुंक्ः इत्यादीनां लक्ष्याणाम् अप्रसिद्धिरेव। अतः तादृशलक्ष्ये ऋत्वसिद्ध्यर्थम् अम्प्रत्याहारे हकारग्रहणम् आवश्यकं। तदर्थं हयवरट् सूत्रे हकारोपदेशः कर्तव्यः इत्यदुक्तं, तद्
न युक्तम्। तर्हि शास्त्रबोधित अजव्यवहित हल् समुदायः साधुः इत्येव। कुत्र राजन् शब्दात् शस् प्रत्यये कृते द्वितीया बहुवचने राजन् शस् इति जाते शकारस्य इत्संज्ञायां लोपे च राजन् अस् इति जाते। इदानीं यचिभम् इति सूत्रेण राजन् शब्दस्य भसंज्ञायां ततः परम् अल्लोपोणः इति सूत्रेण जकारोत्तरवर्त्यकारस्य लोपः क्रियते। तर्हि तत्र जकार नकार संयोगः वर्तते अजव्यवहित हल् समुदायः। तर्हि अयं समुदायः शास्त्रबोधितः वर्तते, अल्लोपोणः इति शास्त्रेण बोधितः वर्तते। अतः शास्त्रबोधित अजव्यवहित हल् समुदायः साधुरेव, शास्त्र अबोधित अजव्यवहित हल् समुदायः असाधुः। तेन बहुपुंक्ः इत्यत्र ककार हकार समुदायः यः वर्तते अजव्यवहित हल् समुदायः सः शास्त्रेण अबोधितः इति कारणात् असाधुः भवति। अतः तादृशानां लक्ष्याणाम् अप्रसिद्ध्या अं प्रत्याहारे हकारग्रहणावश्यकता नास्ति। अतः परममूले यः दोषः उद्भावितः न्यूनताख्यदोषः सोऽपि नास्ति इति परिह्रियते। हयवर्ट् इति सूत्रे हकारस्य प्रयोजनम् उक्तम्। एवं सति हयवर्ट् इति सूत्रे हकार उपदेशस्य प्रयोजनसत्वात् अस्तु तत्रैव हकारः हल् इति सूत्रं मास्तु इत्याशंका जायते। हल् इति सूत्रं मास्तु इत्याशंका कथं? हल् इति सूत्रे हकारो मास्तु इत्येव खलु आशंका कर्तव्या इति चेत् हल् सूत्रे हकाराभावे लकारस्यापि इत्सम्यकत्वात् तस्यापि अपहारात् हल् इति सूत्रमेव न स्यात्। अतः हल् इति सूत्रमेव न स्यात् इति हल् सूत्राभावे कः दोषः इति विचारः क्रियते। अत्र हल् सूत्रसत्त्वेपि चत्वारि प्रयोजनानि वर्तन्ते। हल् सूत्रसत्त्वे वल् रल् झल् शल् इत्येते प्रत्याहाराः सिद्ध्यन्ति। येषु प्रत्याहारेषु हकारस्य ग्रहणं भवति। यदि हल् सूत्रं न स्यात् तर्हि न एते प्रत्याहाराः सिद्ध्येयुः, अपितु ते च प्रत्याहाराः रेफान्ताः एव भवेयुः। अर्थात् शससर् इत्यत्र विद्यमानेन रेफेनैव एते प्रत्याहाराः कृता भवन्ति। तर्हि वर् रर् झल् शर् इत्येवं रीत्या प्रत्याहाराः स्युः। हल् सूत्राभावे वल् रल् झल् शल् इति प्रत्याहाराः न सिद्ध्येयुः यत्र हकारस्य ग्रहणम् इष्टम्। अतः एतेषां प्रत्याहाराणां सिद्ध्यर्थम् एतेषु प्रत्याहारेषु हकारग्रहणार्थं च हल् इति सूत्रं कर्तव्यमेव। अथ प्रथमं प्रयोजनं हल् इति सूत्रसत्त्वे वल् प्रत्याहारः सिद्ध्यति। वल् प्रत्याहारः कस्मिन् विधिसूत्रे उपदिष्टः इति चेत् आर्धधातुकस्य इड्वलादेः इत्यस्मिन् सूत्रे वल् प्रत्याहारः उपदिष्टः। तस्मात् सूत्रात् वलादेः इति पदं रुदादिभ्यः सार्वधातुके इत्यत्र अनुवर्तते। रुदादिभ्यः सार्वधातुके इति इदं सूत्रम् इडागमं विददाति। रुदादिभ्यः पञ्चभ्यः धातुभ्यः परत्र विद्यमानस्य बलादेः सार्वधातुकप्रत्ययस्य इडागमो विधीयते। रुद्धातोः परस्मैपदे लोटि मध्यमपुरुष एकवचने सि प्रत्यये कृते अनुबन्धलोपे रुद् सि इति जाते अस्य आदादिकत्वात् कर्तरिशप् इति सूत्रेण शपि तस्य च अधिप्रभृतिभ्यः शपः इति सूत्रेण लुकि रुद् सि इति जाते सेर्ह्यपिच्च इति सूत्रेण सि प्रत्ययस्य हि इत्यादेशे कृते रुद् हि इति जाते। इदानीम् अत्र इडागमो न स्यात्, यतः यद्यप्ययं सार्वधातुकः तथापि बल् प्रत्याहाराभावात् वर् इति प्रत्याहारसत्वात् तत्र च हकारस्य अग्रहणात् अत्र इडागमो न स्यात्, तस्य बलादि सार्वधातुकत्वाभावात्। अतः हकारस्य बल् प्रत्याहार अनन्तर्गतत्वात् हि प्रत्ययस्य वलादि सार्वधातुकत्वाभावात् अत्र रुदादिभ्यः सार्वधातुके इति सूत्रेण इडागमो न स्यात्। रुदिः इति रूपसिद्ध्यर्थं तत्र इडागमसिद्ध्यर्थं हकारस्य वल् प्रत्याहारे प्रवेशार्थं च हल् इति सूत्रम् उपदेष्टव्यं। तद्वारा वल् प्रत्याहारः सिद्ध्यति, वल् प्रत्याहारे हकारश्च प्रविष्टो भवति, येन हि इत्यादेशस्य वलादि सार्वधातुकत्वं सिद्ध्यति। तत्र रुदादिभ्यः सार्वधातुके इति सूत्रेण इडागमः,
तद्वारा रुदिः इति इष्टरूपं सिद्ध्यति। द्वितीयं प्रयोजनम्। एवमेव रल् प्रत्याहारे हकारग्रहणं न स्यात्। तत्र हकारग्रहणाभावे को दोषः इति चेत् स्निहित्वा स्नेहित्वा इति द्वे रूपे, सिस्निहिषति सिस्नेहिषति इति द्वे रूपे, तत्र रूपद्वयं सिद्ध्यति रल् प्रत्याहारे हकार प्रवेशादेव। कथमिति चेत् उच्यते आदौ सिस्निहिषति सिस्नेहिषति इति रूपसिद्धि कथम् इति वयं पश्यामः। स्निह धातोः सन् प्रत्यय क्रियते। स्निह स इति जाते संज्ञोः इति सूत्रेण द्वित्वे अभ्याससंज्ञायां हलादिशेष इति सूत्रेण आद्यलः शेषे नकार हकारयोर्लोपे अभ्यासे सि स्निह स इति जाते तत्र इडागमे कृते सिस्निह इ स इति जाते षत्वे ततः परं टिपि शपि अतो लोपः इति सूत्रेण अकारस्य लोपे सिस्निहिषति इति रूपं सिद्ध्यति। परन्तु अत्र गुणे कृते सिस्नेहिषति इति रूपं च सिद्ध्यति। तत्र सूत्रं वर्तते रलो विपदाद् हलादे संश्च इति सूत्रम्। इदं सूत्रं किं कथयति? रलन्तो यो धातुः विपदः इकारोकारोपधः रलन्तश्च यो धातुः ततः परत्र विद्यमानः यः सन् प्रत्ययः क्त्वा प्रत्ययश्च तयोः कित्वं विकल्पेन विदधाति इदं सूत्रम्। हलादिः रलन्तः धातुः इकारोकारोपधश्च तादृशो यो धातुः ततः परत्र विद्यमानस्य सनः त्वा प्रत्ययस्य च कित्वं विकल्पेन विदधाति इदं सूत्रम्। तर्हि स्निह धातुः हकारान्तः। यदि रल् प्रत्याहारे हकारग्रहणं न स्यात् तर्हि अयं धातुः हलादिः इकारोपदश्चेदपि रलन्तो नास्ति। अतः रलो विपदाद् हलादे संश्च इति सूत्रेण विकल्पेन सनः कित्वं न स्यात्। विकल्पेन कित्वा भावे तत्र नित्यतया कित्वे किङिति च इति सूत्रेण गुणनिषेध कित्वा भावे किङिति च इति सूत्रेण गुणनिषेधो न स्यात्। सिस्नेहिषति इत्येव रूपं स्यात् न तु सिस्निहिषति इति। सिस्निहिषति इति गुणनिषेधकं रूपमपि इष्टं। किङिति च इति गुणनिषेधद्वारा एवं च किङिति च इति गुणनिषेधप्रवृत्तये सनः कित्वम् अपेक्षितं। सनः कित्वसिद्ध्यर्थं हकारस्य रल् प्रत्याहारे प्रवेशात् ग्रहणेन तद्वारा अयं धातुः स्निह धातुः हलन्तः इति कृत्वा ततः परत्र विद्यमानस्य सनः कित्वं सिद्ध्यति। तद्वारा किङिति च इति सूत्रेण गुणनिषेधश्च सिद्ध्यति। सिस्निहिषति इति रूपं सिद्ध्यति। कित्व अभावपक्षे गुणे च कृते सिस्नेहिषति इति रूपं च सिद्ध्यति इति प्रयोजनम्। एवं च रल् प्रत्याहारे हकारग्रहणाय हल् इति सूत्रम् उपदेष्टव्यमेव। अथ तृतीयं प्रयोजनं। हल् इति सूत्राभावे झल् प्रत्याहारो न स्यात्। तत्र च हकारस्य ग्रहणं न स्यात्। एवं सति अदाग्धाम् इति रूपं न स्यात् इति दोषः। तद्रूपसिद्ध्यर्थं हल् सूत्रम् अपेक्षितं। येन झल् प्रत्याहारः सिद्ध्यति। तद्वारा झलोझलि इत्यस्मिन् सूत्रे झल् प्रत्याहारेण हकारस्य ग्रहणं भवति। तद्वारा अदाग्धाम् इति रूपं सिद्ध्यति। इदं रूपं कथं सिद्ध्यति इति आदौ पश्यामः। दह धातोः परस्मैपदे लुङ् लकारे अडागमे कृते धातोः अदः लुङ् इति जाते लुङः तस् आदेशे तत्र शपं बाधित्वा चिलि विकरण प्रत्यये कृते अदः स तस् इति जाते तसः तस्तस्थमिपां तां तं तामः इति सूत्रेण ताम् आदेशे अदः स ताम् इति जाते बदव्रज हलन्तस्य अचः इति सूत्रेण वृद्धौ कृतायाम् अदाह स ताम् इति जाते दादेर्धातोर्घः इति सूत्रेण हकारस्य घत्वे अदाह स ताम् इति जाते झलोझलि इति सूत्रेण सकारस्य लोपे अदाह ताम् इति जाते दादेर्धातोर्घः इति सूत्रेण हकारस्य घकारे ततः परं गकारस्य जस्त्वेन गकारे ततः परं झषस्तथोर्धोर्धः इति सूत्रेण
तामः तकारस्य धकारे अदाग्धाम् इति रूपं सिद्ध्यति। अत्र अदाह स ताम इत्यवस्थायां हकारस्य झल् प्रत्याहारे अप्रवेशात् झलो झलि इति सूत्रेण सकारस्य लोपो न स्यात्। अदाग्धाम् इत्यत्र सकार श्रूयेत, अदाग्धाम् इति रूपं न स्यात्। अतः झलो झलि इति सूत्रेण सिचः सकारस्य लोपसिद्ध्यर्थं झल् प्रत्याहारे हकार प्रवेशः आवश्यकः। यदर्थं हल् इति सूत्रं च उपदेष्टव्यम्। अथ चतुर्थं प्रयोजनं हल् सूत्राभावे शल् प्रत्याहारे च हकारस्य ग्रहणं न स्यात्। तथा सति कः दोषः इति चेत् अलिक्षत् इति रूपं न स्यात्। अलिक्षत् इति रूपं लिह् धातोः लुङ् लकारे प्रथमपुरुष एकवचने रूपं। लिह् धातोः लुङ् लकारः तत्र अडागमः अलिह् लुङ्, लुङ्स्थाने तिप्रत्ययः, लुङ्गं निमित्तीकृत्य चलिप् प्रत्ययः, चलि विकरण प्रत्ययः शपं बाधित्वा छिले स्थाने शल इगुपदाद् अनिटक् सः इति सूत्रेण क्षादेशे कृते ककारस्य इत्संज्ञायां लोपे अलिह् स तिप् इति जाते, इकारस्य इतश्च इति सूत्रेण लोपे अलिह् स त् इति जाते, होढः इति सूत्रेण हकारस्य ढकारादेशे अलिढ स इति जाते, ढकारस्य षडोक्कसि इति सूत्रेण सकारे परे ढकारस्य ककारादेशे अलिक् स त् इति जाते, सकारस्य इन्क्वादेश प्रत्ययो अपदान्तस्य मूर्धन्यः इत्यादि सूत्र सहकारेण सकारस्य षत्वे अलिक्षत् इति रूपं सिद्धम्। अत्र हल् सूत्राभावे शल् प्रत्याहारो न स्यात्, शर् प्रत्याहारः स्यात्। तथा सति शल् प्रत्याहाराभावे लिह् धातोः शलन्तत्वं न स्यात्। शलन्तत्वाभावे शल इगुपदाद् अनिटक् सः इति सूत्रेण चलि प्रत्ययस्य स्थाने क्षादेशो न स्यात्। शलन्तो यो धातुः इगुपदश्च ततः परत्र विद्यमानस्य चलेः क्षादेशं विदधाति इदं सूत्रं। तर्हि लिह् धातोः शलन्तत्वाभावात् तत्र चलेः क्षादेशो न स्यात्, अलिक्षत् इति रूपं न स्यात्। एवं च अलिक्षत् इति रूपसिद्ध्यर्थं शल् प्रत्याहारे हकार ग्रहणम् आवश्यकं, यदर्थं हल् सूत्रं च आवश्यकं वर्तते। अतः इमानि चत्वारि प्रयोजनानि वर्तन्ते हल् सूत्रोपदेशे। हल् सूत्रसत्वे चतुर्षु प्रत्याहारेषु हकारग्रहणं प्रयोजनम् इत्युक्तम्। किं हल् सूत्रोपदेशस्य एतावन्त्येव प्रयोजनानि वर्तन्ते अथ इतोपि भवितुमर्हन्ति इति प्रश्नः पूर्वोक्तवत् अत्रापि समुपजायते। आम्, हल् सूत्रोपदेशस्य इमानि प्रयोजनानि अतिरिच्य अन्यदप्येकं प्रयोजनं वर्तते। किं तत् प्रयोजनं? हलन्त्यम् आदिरन्त्येन सहेता इत्यनयोः सूत्रयोः यः अन्योन्याश्रयदोषः वर्तते तद्दोषपरिहारश्च हल् सूत्रसत्वे एव सम्भवति। कथम्? आदौ तदर्थं हलन्त्यम् आदिरन्तेन सहेता इत्यनयोः सूत्रयोः अन्योन्याश्रयदोषः कथमिति तत्परिहारः कथमिति च ज्ञातव्यः। तस्मिन् परिहारे हल् सूत्रस्य कीदृशं कारणं वर्तते इत्यपि ज्ञातव्यं। तदत्र पश्यामः। हलन्त्यम् हलन्त्यम् इत्यस्मिन् सूत्रे उपदेशे अजनुनासिक इत् इत्यस्मात् सूत्रात् उपदेशे इति पदम् इत् इति पदं च अनुवर्तते। एवञ्च पदद्वयमिदं सूत्रं हल् अन्त्यम् इति च उपदेशे अन्त्यं हल् इत् स्याद् इत्यस्य सूत्रस्य अर्थः। तर्हि हल् नाम किम् इति अनुक्त्वा हलः इत्संज्ञा विधानं तावत् अयुक्तमेव। हलन्त्यमिति सूत्रात् प्राक् कुत्रापि हल् नाम किम् इति पाणिनिना नोक्तं वर्तते। तर्हि हल् नाम किम् इत्यनुक्त्वा उपदेशे वर्तमानानाम् अन्तिमानां हल् वर्णानाम् इत्संज्ञा विधानं तावत् सुतराम् अयुक्तमेव भाति। तर्हि हल् नाम किम् इति ज्ञातव्यं। यतः वाक्यार्थज्ञानं प्रति पदार्थज्ञानं कारणं। तर्हि हलन्त्यम् इति सूत्रवाक्यार्थः यः वर्तते उपदेशे अन्त्यं हल् इत् स्यात् इति
अस्मिन् वाक्ये यत् पदं वर्तते हल् इति तदर्थः अज्ञातः वर्तते। अतः पदार्थस्य अज्ञानात् अस्य वाक्यस्याप्यर्थः अज्ञात एव। अतः हल् नाम किमिति ज्ञातव्यं हलन्त्यमिति सूत्रवाक्यार्थसिद्धये। तर्हि हल् नाम किं? हल् इति कश्चन प्रत्याहारः। प्रत्याहारश्च कथं सिद्ध्यति? आदिरन्तेन सहेता इति सूत्रेण सिद्ध्यति। को अर्थः अस्य आदिरन्तेन सहेता इत्यस्य? आदिः अन्त्येन सह इता इति पदच्छेदः। अन्त्येन इता सहितः आदिः मध्यगानां संज्ञा स्यात् स्वस्य च रूपस्य इत्यस्य सूत्रस्य अर्थः। अन्तिमः इत्सम्यकः वर्णः येन केनापि आदिमवर्णेन युज्यते, यत् स्वरूपं लभ्यते तथा योजनेन तत् स्वरूपं काचित् संज्ञा भवति। सा च संज्ञा अन्तिम इत्सम्यकवर्णानाम् आदिमवर्णस्य च मध्ये ये वर्णाः पतिताः तेषां च संज्ञा भवति इति कथयति इदं सूत्रम्। तर्हि हल् इति प्रत्याहारश्चेत् लकारः यः अन्तिमः इत्सम्यकः वर्तते सः हयवर् इति सूत्रे विद्यमानेन हकारेण सह योजने हल् इति प्रत्याहारः भवितुम् अर्हति। परन्तु हल् प्रत्याहारः इदानीं न स्यात्, यतः लकारस्य इत्संज्ञाया असत्वात्। लकारस्य इत्संज्ञा केन सिद्ध्यति इति चेत् हलन्त्यमिति सूत्रेण लकारस्य इत्संज्ञा वक्तव्या। एवञ्च इदानीं किम् आयाति? आदिरन्तेन सहेता इत्यस्मिन् सूत्रे इच्छब्दार्थः अप्रसिद्धः वर्तते। एवञ्च अस्मिन् अपि सूत्रवाक्यार्थे एकस्य पदस्य इत्पदस्य अर्थः अज्ञातः इति कारणात् अस्यापि वाक्यस्य अर्थः अज्ञात एव। अतः इत्पदार्थज्ञानं केन भवति इति चेत् हलन्त्यमिति सूत्रेण जायते। च लकारस्य इत्संज्ञा हलन्त्यमिति सूत्रेण जायते। लकारस्य इत्संज्ञायां सत्याम् एव हल् प्रत्याहारश्च सिद्ध्यति इति एवं रीत्या हलन्त्यम् आदिरन्तेन सहेता इत्यनयोः सूत्रयोः अन्योन्याश्रयदोषः वर्तते। अयं दोषश्च कथं परिहृतः इति चेत् हलन्त्यमिति सूत्रम् आवर्तते इत्युक्तम्। आवृत्तस्य सूत्रस्य अर्थः कः इति पश्यामः। हलन्त्यमिति इदं सूत्रम् एकपदात्मकम्। हलि अन्त्यं हलन्त्यम् इति सप्तमी तत्पुरुषसमासः कृतः वर्तते। हलि इति शब्दस्य या हल् इति सूत्रे इत्यर्थः। एवञ्च हल् सूत्रे यो अन्तिमः वर्णः अन्त्यः तस्य इत्संज्ञा भवति इति हल् सूत्रे लकारस्य इत्संज्ञा सिद्धा। तस्यापि लकारस्य इत्संज्ञा हल् संज्ञाम् अनुपजीव्यैव सिद्धा वर्तते। अतः इदानीम् आवृत्तेन हलन्त्यमिति सूत्रेण लकारस्य इत्संज्ञा सिद्धा। तेन लकारेण इत्संज्ञकेन आदिः अकारः युज्यते, हल् प्रत्याहारश्च सिद्ध्यति। ततः परम् उपदेशे अन्त्यं हलित् स्यादित्यर्थकेन हलन्त्यमिति सूत्रेण हल् वर्णानां च इत्संज्ञा सिद्ध्यति। एवं रीत्या हलन्त्यम् आदिरन्तेन सहेता इत्यनयोः अन्योन्याश्रयदोषः परिहृतः। एवञ्च अस्मिन् परिहारे हल् सूत्रसत्त्वे एव अयं परिहारः सम्भवति इति कारणात् हल् सूत्रम् आवश्यकमेव। तर्हि हल् सूत्रस्य इदमप्येकं प्रयोजनं यदि अस्ति तर्हि इदं प्रयोजनं कथं त्यक्तं? चतुर्षु प्रत्याहारेषु एव वल् रल् झल् शल्षु हकारग्रहणार्थं हल् इति सूत्रं पठनीयम् इति चत्वारि प्रयोजनानि एव कथं परिगणितानि? इदम् अन्योन्याश्रयदोष परिहारे हल् सूत्रस्य आवश्यकता वर्तते इति इदं प्रयोजनं कथं त्यक्तम् इति प्रश्नः समुदेति। अयम् अन्योन्याश्रयदोष परिहारः हल् सूत्राभावेपि सम्भवति इति समाधानं मनसि निधाय इमानि चत्वारि प्रयोजनानि एव ग्रन्थकारेण भट्टोजिदीक्षितेन परिगणितानि वर्तन्ते। अतः अन्योन्याश्रयदोष परिहारस्य प्रकारान्तरेण वारणसम्भवात् प्रयोजनमिदं परित्यक्तम्। तर्हि कथं सः अन्योन्याश्रयदोषः परिह्रियते इति प्रश्नः समुदेति। तर्हि हल् इति सूत्राभावे शससर् इत्येव सूत्रं स्यात्। तर्हि हर् रन्त्यम् इति सूत्रं कृत्वा अयं दोषः परिह्रियते। हर् रन्त्यम् इत्यस्य अयम् अर्थः अन्तिमस्य रेफस्य इत्संज्ञा इत्यर्थः। ततः परम् अन्तिमानां हर् प्रत्याह उपदेशे अन्तिमभूतानां हर् वर्णानाम् इत्संज्ञा इति च अर्थः। एवञ्च शशसर् इत्यत्र रेफस्य अन्तिमत्वात् तस्य इत्संज्ञा सिद्ध्यति। तद्वारा आदिरन्तेन सहेता इति सूत्रेण हर् प्रत्याहार निष्पत्त्युत्तरं ततः परं हर् रन्त्यम्
उपदेशे अन्त्यं हर् स्यात् इत्यर्थकेन हर् रन्त्यम् इति सूत्रेण हर् वर्णानाम् उपदेशे वर्तमानानाम् अन्तिमानाम् इत्संन्यास सिद्ध्यति इति अन्योन्याश्रय दोषः परिह्रियते। इत्थम् अन्योन्याश्रय दोष परिहारः हर् रन्त्यम् इति न्यासेनापि संभवात् हल् इति सूत्रेणैव साधनीयम्। हल् प्रत्याहारेणैव अयम् अन्योन्याश्रय दोषः परिहर्तव्यः इति नास्ति निर्बन्धः। एवं सति हल् सूत्रस्य अन्योन्याश्रय दोष परिहारः एकं प्रयोजनम् इति न वक्तव्यम्। तर्हि हल् इति सूत्रस्य किं प्रयोजनम् इति चेत् एतेषु चतुर्षु प्रत्याहारेषु केषु वल् रल् झल् शल्षु एतेषु प्रत्याहारेषु हकारग्रहणमेव मुख्यं प्रयोजनम् इत्यायाति। अतः आहत्य हयवर्ट् इति सूत्रेपि हकारोपदेशः आवश्यकः, हल् सूत्रेपि हकारोपदेशः आवश्यकः। तत्तत् प्रत्याहारेषु हकारग्रहणार्थं तद्वारा बहूनां लक्ष्याणां सिद्ध्यर्थं च। अतः हयवर्ट् इति सूत्रेप्यकारोपदेशः आवश्यकः, हल् सूत्रेप्यकारोपदेशः आवश्यकः इति सिद्धान्ति।